बृहस्पति कवच के पाठ से व्यक्ति को आध्यात्मिक ज्ञान की प्राप्ति होती है और व्यक्ति संसार में एक अलग पहचान बनाने में सक्षम होता है। बृहस्पति कवच के पाठ से घर में सुख शांति बनी रहती है, विवाह में आ रही रुकावटें कम होती हैं और कार्य क्षेत्र में निरंतर सफलता मिलती है। ॐ अस्य श्री बृहस्पति कवच स्तोत्र मन्त्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः गुरुर्देवता गं बीजं श्रीशक्तिः क्लीं कीलकं गुरुप्रीत्यर्थं जपे विनियोगः। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः, जिह्वां पातु सुराचार्यो नासां मे वेदपारगः, मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः, भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः, स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः, नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः, कटिं पातु जगद्वन्द्यं उरु मे पातु वाक्पतिः, जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा, अन्यानि यानि चाङ्गानि रक्षेण मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः, जिह्वां पातु सुराचार्यो नासां मे वेदपारगः, मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः, भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः, स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः, नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः, कटिं पातु जगद्वन्द्यं उरु मे पातु वाक्पतिः, जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा, अन्यानि यानि चाङ्गानि रक्षेण मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः, जिह्वां पातु सुराचार्यो नासां मे वेदपारगः,। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यम् उरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन् मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यम् उरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन् मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यम् उरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन् मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यम् उरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन् मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यम् उरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन् मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यम् उरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन् मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यम् उरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन् मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यम् उरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन् मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यम् उरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन् मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन् नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्।